एयम आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी आदौ मुख्य वार्ताः द्रौपदी मुर्मूवर्या भारतस्य पञ्चदशतमा राष्ट्रपतित्वेन निर्वाचिता शपथग्रहण समारोहः सोमवासरे संसदः केन्द्रीय कक्षे आयोजयिष्यते भारत ब्रिटेन उभौ देशौ शिक्षायाः पारस्परिक मान्यतायाः द्वयोः सहभागिता ज्ञापनयोः हस्ताक्षरं कृतवन्तौ अपि च श्रीलंकायाः नवनिर्वाचित मन्त्रिमण्डलस्य अद्य शपथग्रहण समारोहः भविष्यति प्रियाः श्रोतारः देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम् भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु अनवधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु मुखनासिकावरकं धारयन्तु दैहिकदूरतां पालयन्तु पाणिपादं च यथासमयं प्रक्षालयन्तु यतोहि औषधमपि समवधानतापि इदानीं वार्ताः विस्तरेण द्रौपदी मुर्मूवर्या भारतस्य पञ्चदशतमा राष्ट्रपतित्वेन निर्वाचिता शपथग्रहण समारोहः सोमवासरे संसदः केन्द्रीय कक्षे आयोजयिष्यते राष्ट्रपति निर्वाचनस्य अथ राज्यसभायाः महासचिवेन पीसी मोदिना मतगणना प्रक्रियानन्तरं सुश्री मुर्मूवर्यायाः मतदानम् उद्घोषितम् अनया मतदाने चतुष्षष्टि प्रतिशतानि मतदानानि प्राप्तानि तत्रैव विपक्षिदलस्य यशवन्त सिन्हा इत्यनेन 38 मतदानानि सम्प्राप्तानि अस्मिन् क्रमे राष्ट्रपतिः रामनाथ कोविन्दः तां प्रति शुभकामनाः अयच्छत् अत्रावसरे प्रधानमन्त्री नरेन्द्रमोदी रक्षामन्त्री राजनाथ सिंहः गृहमन्त्री अमितशाहः भाजपेति दलाध्यक्षः जगत प्रकाश नड्डा इत्यादयः नेतारः द्रौपदी मुर्मूवर्यायै शुभकामनाः प्रदत्तवन्तः भारत ब्रिटेन उभौ देशौ शिक्षायाः पारस्परिक मान्यतायाः द्वयोः सहभागिता ज्ञापनयोः हस्ताक्षरं कृतवन्तौ अनेन ज्ञापनेन भारत ब्रिटेनयोः मध्ये भारत शिक्षायाः क्षेत्रे वृद्धि भविष्यति अपि च अल्पकालिक द्विपाक्षिक गतिशीलतायाः योग्यतायाश्च पारस्परिक मान्यतापि सुनिश्चिता भविष्यति श्रीलंकायाः नवनिर्वाचित मन्त्रिमण्डलस्य अद्य शपथग्रहण समारोहः भविष्यति तत्रस्थिते राष्ट्रपति कार्यालयेन संसूचितं यत् अयं समारोहः अद्य प्रातः 9 प्रधानमन्त्रिणः कार्यालये आयोजयिष्यते अवधेयं वर्तते यत् रानिल विक्रमसिंघेवर्येण संसदि न्यायमूर्तिनः जयन्त जयसूर्यायाः उपस्थितौ श्रीलंकायाः राष्ट्रपतित्वेन शपथवचनं ह्यः स्वीकृतम् ध्यातव्यमस्ति यत् रानिल विक्रमसिंघे इत्यस्य निर्वाचनानन्तरं प्रदर्शनकारिणः प्रोक्तवन्तः यत् ते रानिलवर्यं राष्ट्रपतित्वेन नैव स्वीकुर्वन्ति प्रशासनेन सूक्ष्मलघु मध्यम उद्यमस्य एमएसएमई आइडिया मैराथन 2022 इत्यस्यान्तर्गतं 57.2 विचारेभ्य स्वीकृति प्रदत्ता एवंच वित्तीय सहायतायै सूक्ष्मलघु मध्यम उद्यमस्य सम्बद्धानां 96,100 ट्रेडमार्क इत्येतेषां प्रतिपूर्तिरपि प्रशासनेन कृता सूक्ष्मलघु मध्यम उद्यमस्य राज्यमन्त्रिणा भानुप्रतापसिंहवर्मणा इयं सूचना प्रख्यापिता भारतीय क्रिकेट नियन्त्रण बोर्ड इत्यस्य अध्यक्षेण सौरव गांगुली इत्यनेन विज्ञापितं यत् साम्प्रतं एशिया कप प्रतिस्पर्धायाः आयोजनं संयुक्त अरब अमीराते भविष्यति इतः प्राक् श्रीलंकादेशे एशिया कप प्रतिस्पर्धा सुनिश्चिता जाता आसीत् परञ्च साम्प्रतं इयं प्रतिस्पर्धा संयुक्त अरब अमीराते आयोजयिष्यते यतोहि अत्र वृष्टिः नैव भवति भारतीय प्रशासनेन 47,700 अन्तर्जाल पटलानि 94 यूट्यूब वाहिन्यः 19 सामाजिक अन्तर्जाल जालीय पटलानि प्रतिबन्धानि कृतानि यतोहि ते भारत विरुद्ध कार्याणि कुर्वन्ति अस्मिन् सम्बन्धे सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः उक्तवान् यत् मन्त्रालयः एतेषां विरुद्ध कठोर दण्डाः प्रदास्यति एतेषां दण्डानां निर्धारणं सूचना प्रौद्योगिकी एक्ट 2000 अन्तर्गतं भवति इति वार्ताः